कर्कक्षय अनुपसर्गाल्लिप्पविन्द इति सूत्रं दृष्टवन्तः। तत्र अन्ते उदाहरणद्वयम् अवशिष्टमस्ति। अनुपसर्गाल्लिप्पविन्द इति सूत्रमस्ति। विजयमहोदयः भवतीः उद्दिश्य उच्यते अनुपसर्गाल्लिप्पविन्द इति सूत्रं पश्यन्तु। तत्र लिप्पः लिङ्गः पारयः पारयः वेदयः उभयवेदः इत्येतानि रूपाणि दृष्टानि। अनन्तरं चेतयः चेतयः इति रूपं चिति संज्ञाने इति धातोः उत्पन्नं भवति। निजन्तधातोः अत्रापि उदाहरणं चेतयः अन्य सूत्रेण अनुसर्गादिनः चिति धातुः निजन्तचिति इत्यस्मात् अनेन सूत्रेण शप्रत्ययः शप्रत्ययनिमित्ते पुनः शपुप्रत्ययः चिति इत्यत्र इकारस्य गुणः अयादेशः आगोगुणी इत्यनेन कर्तुं तेन चेतय इति निबन्धकार्यः तस्मात् सुभाषितादिषु चेतयः रूपं स्वीक्रियते। एवम् अनन्तरं सातिः अत्र सूत्रे साति इत्युक्ते तस्य विषये कौमुद्यां विवरणं दृश्यते। सातिः सुखार्थः सौत्रः हेतुमन्यर्थः। साति धातुः धातुपाठे नास्ति। अयं सौत्रः धातुः सुखार्थः भवति। अयं सुखम् अर्थः एषः सुखार्थः तादृशः अयं साति धातुः। अस्मात् धातोः निष्प्रत्ययः तस्मात् अनेन सूत्रेण शप्रत्ययः पुनः शप्रत्ययनिमित्तीकृत्य पुनः शपुप्रत्ययः पुनः अयादेशः आगोगुणीकर्तृकं सातयः इति। अत्र सर्वत्रापि पाठरूपो स्त्रियामिति सूत्राश्रयेण शप्रत्यय अभावे प्रत्ययः अपि भवति। शपोः असरूपत्वात् तेन नाम सात् इत्यस्मात् प्रत्ययः नाम सात् करोति इति सात् साति इति साति वक्तव्यं। कर्तृत्वे प्रत्ययः नाम शप्रत्ययः अपि कर्तृत्वे उक्तः। पासरूपन्यायेन पुनः कर्तृत्वे एव प्रत्ययः तेन साति इत्यस्मात् अनुबन्धलोपः प्रत्ययः सर्वोपि कृत्वा सात् इत्येव शिष्यते। अस्मात् स्वादिष्टादिषु सात् इति रूपं सिद्ध्यति। तदेव उच्यते सात् परमात्मा। सां नाम परमात्मा इत्यर्थः। वेद अपृक्तस्य इति सूत्रं विकारस्य उपदेशाजन्नास्ति इत्यनेन लोपः। उपदेशाजन्नास्ति इत्यनेन वित्सम्य तस्य लोपः इत्यनेन लोपः। उपदेशेन विप्रत्ययमाश्रित्य नेरन्ति इत्यनेन लोपः कर्तुं शक्यते। अन्यादि आर्धधातुकप्रत्ययः इत्युक्ते विप्रत्ययः। अतः तादृश विप्रत्यये परे लोपः इति वक्तुं शक्यते।
एवं क्विक् अनिप्रत्ययः इति नाम अनिरादौ आर्धधातुकम् एवं क्विक् अनिप्रत्ययः अपि भवितुमर्हति सेक्ट् अनिति इत्यत्र अन्यपदार्थेन क्वचित् धातुः विद्यते क्वचित् प्रत्ययः विद्यते तदेव अनिरादौ आर्धधातुके तस्य करोति अनिरादौ आर्धधातुके अनेन लोपस्यापि इत्युच्यते यत्र इडादिः आर्धधातुकः वर्तते तत्र आर्धधातुकं वर्तते तत्र न भवति यत्र अनिरादि आर्धधातुकं भवति तत्र लोपः भवति तेन व्युत्पत्ति अनिरादि आर्धधातुकप्रत्ययः अतः तेन लोपः इति वक्तुं शक्यते फलादिति अस्ति तदेव सा तदेव मया उक्तम् आनिपदेन नलिप्यते इति यस्मात् सः नलिप्यते नाम इति यस्मात् सः इति विग्रहं वदेम तर्हि धातुः अनिट् गृह्यते तदेव सेट् धातुः अनिट् धातुः वेट् धातुः इति व्यवहारः एवमेव सिद्ध्यते न विद्यते धातोः यस्मात् सः न विद्यते यस्मात् सः इति वक्तव्यम् इदानीम् अत्र साति इति धातुः अनिट् इति वक्तव्यं सूत्रे निर्दिष्टः साति इति सत्यं अनिकः भवति एवं उद्दूदन्तैः इति कारिकया ऊदन्त धातून् विहाय सर्वे धातवः सेटः इत्यस्ति परन्तु अयं सौत्रः धातुः इति कृत्वा तथा वक्तव्यं स्यात् वस्तुतः सात् इत्येव धातुः अयम् अनेकात् कथं जातः इत्युक्ते निजद्वारा जातः एवं शप्रत्ययः भवति तर्हि सातयः इति रूपं निष्पन्नम् इदानीं सातयः इत्यस्मिन्नेव अर्थे सात् इति रूपं साधयितुं कौमुदीकारैः यत्नः क्रियते केवलं निजहितात् नास्ति एवं निजत्तात् धातुरेव सातयति इति सातयति सुखयति इत्यर्थे सातयति इति रूपं सातयति इत्यर्थे सात् इति सिद्ध्यति कथं सिद्ध्यति इत्युक्ते साति इत्यस्मात् निजन्तात् प्रत्ययः अत्र कथं सिद्ध्यति इत्युक्ते साति इत्यस्मात् क्विक् अत्र सर्वात्मना
प्रत्ययस्य लोपः भवति कृत्वा नेरन्ति इत्यनेन इकारस्यापि लोपे सति सात् इति सिद्ध्यति इति स्थितिः। इदानीम् अत्र कृष्णमहोदयेन एवं कलामहोदयानां च प्रश्नः अस्ति, अत्र निलोपः कथं भवति, अयं धातुः अणित् इति कथं ज्ञायते इति प्रश्नः। नेरन्ति इति सूत्रेण निलोपः उच्यते। नीच् प्रत्ययः तत्र भवतां महाशयः मया पूर्वतेन अग्रिमः इदानीं भवतां महाशयेन इदानीं प्रत्ययः साति इत्यत्र नीच् प्रत्ययः नेरन्ति इति सूत्रेण यत्रापि लोपः उच्यते तत्र प्रत्ययनिमित्तत्वम् अङ्गीक्रियते। एतन्तु युक्तं, परन्तु कलामहोदयानां अन्यः प्रश्नः, अत्र अयं साति इति धातुः अनित् इति कथं ज्ञायते, तदेव निजन्तान्तेन एव खलु इति। तदेव अनित् इति पदेन बहुव्रीहिणा धातुः गृह्यते वा प्रत्ययः गृह्यते वा इति आधारेण मया प्रतिज्ञा। बहुव्रीहिणा अनित् इत्यत्र बहुव्रीहिणा क्वचित् धातोः ग्रहणं क्वचित् प्रत्ययस्यापि ग्रहणम् अस्ति। न विद्यते इत् यस्य सः इति वयं षष्ट्यन्तं वदामः, षष्ठीगर्भितबहुव्रीहिं वदामः, षष्ठीबहुव्रीहिं, तदा प्रत्ययः भवति। न विद्यते इत् यस्मात् इति वदामः तर्हि पञ्चमी गर्भबहुव्रीहिः, तदा धातुः अनित् भवति। इदानीम् उभयथा अपि व्यवहारः अस्ति। अयं सेट् धातुः अनित् धातुः इत्यपि शृणुमः, बहुत्र ग्रन्थेषु अस्ति। सेटः धातवः, वेटः धातवः, अनितः धातवः इत्यस्ति। अनित् धातुः कथं भवति, प्रत्ययस्य उपरि विडागमः उच्यते इत्युक्ते इयम् एका युक्तिः। अत्र पञ्चमी समासेन विग्रहं स्वीकृत्य अनित् पदेन धातुः वक्तुं शक्यते। अन्यथा तत्र गौणप्रयोगः अङ्गीकर्तव्यः भविष्यति। गौणप्रयोगः इत्युक्ते तदा नास्ति। इदानीं प्रत्ययः परः एव भवति। इदानीं सेट् धातुः इति व्यवस्था अस्ति, सेट् अनिट् वेट् इति व्यवस्था अस्ति। इदं कथं युज्यते, धातोः परस्य बलादि प्रत्ययस्य इडागमः, धातोः परस्य बलादि प्रत्ययस्य इडागमः निषेधः, धातोः परस्य बलादि प्रत्ययस्य विकल्पः, इडागमः विकल्पः। इदानीं सर्वमपि सूत्रं सर्वमपि सूत्रं स्पष्टं खलु, सूत्रस्य कश्चन अंशः भवद्भिः दृश्यते इति भासते। नेरन्ति इति सूत्रेण अनिडादि आर्धधातुकप्रत्ययः परः भवति तर्हि पूर्वं विद्यमाननिच् प्रत्ययस्य लोपो भवति इत्युच्यते। अनिडादि आर्धधातुकप्रत्ययः इत्युक्ते इदानीं भवताम् अवगमनाय कर्ता इति वदामः, करोति इति कर्ता, करोति इति कर्ता इत्यत्र कृधातोः तुच् प्रत्ययः कृ इत्यस्ति। इदानीं तुच् प्रत्ययः कीदृशः इत्युक्ते अनिडादि आर्धधातुकप्रत्ययः। यदि एवं भवताम् उदाहरणार्थं मया उक्तं, यदि निजं च कृधातुः स्वीक्रियते, कारयति इत्यर्थे वदामः तर्हि किं भवति, कारी इति निजन्तधातोः तुच् प्रत्ययः, कारी तृ इत्यस्ति। तदा किं भवति, कारी तृ, कारी इत्यत्र इकारस्य गुणः नाम तुच् प्रत्ययस्य इडागमः कारयिता इति भवति। कर्ता कारयिता चेव प्रेरकश्च अनुमोदकः इति कश्चन श्लोकः इदानीं स्मर्यते भवतु।
इदानीं करोति इति वयं वदामः तर्हि कर्ता इत्यस्ति करोति इति कर्ता कारयति इति वयं यदा वदामः तदा कारी इति निजन्तधातुः तृच् प्रत्ययः कारी तृच् इदानीं तृच् प्रत्ययं निमित्तीकृत्य इडागमः किमर्थं जातः इत्युक्ते अयं निच् रहितस्थले अयम् आनिच् चेदपि निच् सहितस्थले अयं सेट् जातः इति कृत्वा सेट् नाम अस्य तृच् प्रत्ययस्य इडागमः भवति तेन कारी इत्तु इति भवति कारी इत्तु इदानीं पुनः अत्र कारी इत्यत्र इकारस्य सार्धकार्धात् इत्यनेन पुनः आयादेशः कारयितृ सुवांशकार्येषु कारयिता इडागम प्रसङ्गः धातोः एव भवति प्रत्ययस्य एव भवति इति नियमः नास्ति यत्र अनिदाय आर्धधातुकप्रत्ययः अभूतोत्तरत्वेन वर्तते तदा पूर्वं विद्यमानस्य निच् प्रत्ययस्य लोपो भवति इत्येव सः धातुः वा सः प्रत्ययः वा इति तादृश चर्चा अनपेक्षिता अस्माकं समभागिनः वस्तुन्ति वद अस्माकं च समभागिनः वस्तुन्ति कर्ता कारिता सेवा इदानीं एवं वदामः क्विप् इति प्रत्ययः अस्ति सः प्रत्ययः कीदृशः प्रत्ययः बकारादिप्रत्ययः क्विप् वस्तुतः बकारादिः पुनः सः अपि लुप्यते इति कृत्वा सर्वं लुप्तः तत्र बकारादित्वमपि नास्ति इदानीम् अत्र आर्धधातुकधर्मं वयम् आनेतुं शक्नुमः परन्तु बलादित्वं स्थानिवद्भावेन आनेतुं न शक्नुमः अतः अत्र अनिदादि आर्धधातुकप्रत्ययः अस्ति इति स्वीकर्तव्यं भवेत् एवम् इदानीं वयं चिन्तयामः इदानीं साति क्विप् इत्यस्ति क्विप् सर्वोऽपि सः लुप्तः इदानीं प्रत्ययलक्षणेन तत्र आर्धधातुकत्वं समुदायधर्मम् आदेष्टुं शक्नुमः प्रत्ययत्वम् आदेष्टुं शक्नुमः एवमेव आर्धधातुकत्वमपि आदेष्टुं शक्नुमः प्रत्ययलक्षणेन परन्तु बलादित्वम् आदेष्टुं न शक्नुमः एवं प्रत्ययस्य आर्धधातुकं आर्धधातुकं शेषः इत्यनेन क्रियते उच्यते इदानीं तस्य लोपेपि प्रत्ययलक्षणेन प्रत्ययलोपे प्रत्ययलक्षणम् इति प्रत्ययलक्षणेन तत्र प्रत्ययत्वम् आर्धधातुकत्वम् उभयमपि स्वीकर्तुं शक्नुमः बलादित्वं स्वीकर्तुं न शक्नुमः यतः समुदायधर्मस्य अतिदेशः भवति इति सिद्धान्तः समुदायधर्माणामेव अतिदेशः व्यक्ति नाम वैयक्तिकधर्माणाम् अतिदेशो नास्ति इत्युच्यते एतद् लोकपरिमितिः इदानीं पुत्रः पितृस्थाने कार्यालयं गच्छति पितुः स्वास्थ्यं सम्यक् नास्ति इति दिशा अतः इदानीं पितुः यत् गौरवं नाम कर्मचारिभिः इतरैः दीयते तद् गौरवं पुत्रमपि नाम गच्छति पुत्रेपि तादृशी भावना कर्मचारिणां भवति अयं मे अधिकारिणः पुत्रः इति परन्तु नाम तादृशसमुदायधर्मस्य अतिदेशः अस्ति चेदपि वैयक्तिकधर्मस्य अतिदेशः नास्ति नाम पितुः यत् हस्ताक्षरं तत् पुत्रेण कर्तुं न शक्यते पितुः हस्ताक्षरं पित्रा कर्तव्यम् एवमेव पितुः यत् वैयक्तिकधर्मं शेषः भवति तत् पुत्रे नातिदिश्यते अतिदेशानपि तत् न लभ्यते समुदायधर्माणामेव अतिदेशः वैयक्तिकधर्माणाम् अतिदेशः नास्ति इति कृत्वा अत्र आर्धधातुकत्वं प्रत्ययत्वम् उभयमपि क्विपि अतिदेष्टुं शक्यते बलादित्वं तु अतिदेष्टुं न शक्यते बलादित्वम् अतिदेष्टुं न शक्यते इत्युक्ते स्थानिवद्भावेन वर्णस्य धर्मस्य वल्त्वस्य अतिदेशः नास्ति प्रत्ययलक्षणेन वा स्थानिवद्भावेन वा वर्णमात्र नाम वैयक्तिकधर्मात् अनतिदेशात् एवं
एवम् एवम् अतः अत्र सामान्यातिदेशे विशेष अनतिदेशः इति अयमेव न्यायः पूर्वोक्त समुदायधर्माणाम् अधिदेशः नाम वैयक्तिकधर्माणाम् अनुदेशः इति न्यायः किञ्चित् नाम अनया अपि पङ्क्त्या उच्यते सामान्यातिदेशे विशेष अनतिदेशः इत्यादिकम् उच्यते पुनः किं सामान्यं कः विशेषः इति चर्चा अनन्ता भवति भवतु इदानीं सः मास्तु एवञ्च अत्र विप्रत्ययस्य आध्यात्मिकत्वम् एवं प्रत्ययत्वम् उभयं लब्धं चेदपि बलादित्वस्य स्थानिवद्भावेन प्रत्ययलक्षणेन वा अलाभात् अत्र आददातिकत्वं मात्रम् अस्ति बलाद्याददातिकत्वं नास्ति इत्युक्त्वा आददातिकस्य इक्वलादेः इत्यनेन इडागमप्रसक्तिः नाम न भवति अतः अनिडाद्याददातिकप्रत्ययः अत्र अस्ति इति कृत्वा नेरनिडि इत्यनेन लोपः तेन सातयति इत्यर्थे साति इति निजन्तधातोः इति नाम सर्वलोकिनः पुनः प्रत्ययलक्षणं स्वीकृत्य साति इत्यत्र इकारस्य नेरटि इत्यनेन लोपं कृत्वा सुभाषिकारेषु सात् इति सिद्ध्यति इदमुक्तं परन्तु अत्र ग्रन्थेषु किमपि प्रमाणम् अस्ति वा न वा इति द्रष्टव्यं यावत्पर्यन्तं ग्रन्थेषु प्रमाणं न दृश्यते तावत्पर्यन्तं तत् सत्यमिति न चिन्तयामः भवतः महाशयः अत्र नाम साति इत्यस्य नाम सात् इत्येव धातुः अत्र धातारेव आकारः स्यात् महोदय कथमोक्तं सातिः धातारेव आकारः अस्ति इति तथैव कल्पना कृता सातिः सौत्रः धातुः एव तथा उक्तम् तथैव भवति अन्यथा सात् इत्यस्मात् सत् इत्यस्मात् वा भवति तर्हि साति इत्येव भवति एवमेव तदेव इदानीं साति इति वा छेदं कर्तुं शक्नुमः साति इत्येव नाम निजन्तधातुः इति वा सात् इत्येव निजरहितधातुः तस्मात् निजसत्यपि साति इत्येव भवति साति इति निजं सत् इत्येव धातुः तस्य निचि सति सात् इति भवति इति उभयतः वक्तुं शक्नुमः अत्र अस्मिन् विषये तथा चर्चा न दृश्यते कुत्रापि ग्रन्थे एवं यः दीर्घः जातः तस्यापि निवृत्तिर्भवति इदानीं संयोगशिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः इत्यस्ति निचं निमित्तीकृत्य वृद्धिः जाता इति कृत्वा निचः लोपे सति तदपि निवर्त्येत इति सामान्यः अत्र प्रत्ययलक्षणेन दृष्ट्या आकारः अस्ति इत्येव वक्तव्यम् अत्रापि अन्यत् प्रत्ययलक्षणं विप्रत्ययनिमित्तीकृत्य प्रत्ययलक्षणम् अन्यत् निष्प्रत्ययनिमित्तीकृत्य आकारदृष्ट्या पुनः प्रत्ययलक्षणम् एकं क्षणम् अत्र अन्यत्र व्याख्यानिकं किं दत्तम् Anche
एवम् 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 अथवा भवन्तः एवं चिन्तयन्तु अत्र न न द्रष्टव्यमपि एवमेव वस्तुतः वयम् अत्यन्तं मन्दया नाम रीत्या चलामः एवं मन्दगमनं कुत्रापि प्रार्थने नासीत् मासत्रयं जातमिति मन्ये इतोपि वयं पूर्वक्रीडनकस्य आरम्भे एव स्मः एवम् दृष्टवन्तः अतः मम अस्माभिः समयः चिन्तनादिकं अन्यः एव दातव्यः साध्य नाम चिन्तनार्थम् एवं नूतनसूत्र अध्ययनार्थं नाम सर्वस्यापि कृते अयमेव समयः इत्युक्ते एवं भवति इति मन्ये सात्वन्तो भक्ताः सात्वन्तः भक्ताः नाम अत्र सात् इति परमात्मा इत्यर्थे संसाध्य तादृश परमात्मा अस्य अस्ति रक्षकत्वेन इत्यादि अर्थं स्वीकृत्य परमात्मा अस्य अस्ति सात् अस्य अस्ति इत्यर्थे मधु प्रत्यये सति तस्य बहुवचने सात्वन्तः इति उच्यते अत्र कश्चन सामान्यप्रश्नः सात् मतुप् सात् मतुप् इत्यत्र मकारस्य स्थाने वकारादेशः भवति सात् वक्तु इत्यस्ति इदानीं सात् वक्तु इत्यत्र सात् इत्यत्र तकारस्य जष्टं किमर्थं नास्ति इति सामान्यप्रश्नः तस्य समाधानम् उच्यते तसौ मत्वर्थे इति सूत्रेण अत्र तकारान्त अङ्गस्य मतु प्रत्यये परे भसंज्ञा भवति न तु पदसंज्ञा सकारान्तं तकारान्तं च अङ्गं भम् इति संज्ञां लभते मतु प्रत्यये परे वस्तुतः मतु प्रत्ययः हलादिप्रत्ययः अस्ति इति कृत्वा हलादिप्रत्यये परे स्वादिश्वसर्वनामस्थाने इति सूत्रेण पदसंज्ञा स्यात् पदसंज्ञां स्वीकृत्य झलान्तेषोऽन्ते इति सूत्रेण जष्टुं स्यात् इति प्रश्नः तस्य समाधानं किमुक्तम् इत्युक्ते अत्र तकारान्तम् अङ्गं सात् इत्यस्ति इति कृत्वा एवंविध तकारान्त अङ्गस्य मतु प्रत्यये परे भसंज्ञा एव भवति मतु हलादिप्रत्ययः अस्ति चेदपि पदसंज्ञा नास्ति अतः सात्वन्तः इत्येव भवति एवम् अत्र इदं सर्वं तु बालमनोरमम् अस्ति एव अनन्तरं सहमर्षणे साहयः संवचने इति धातोः निजन्तात् साही इत्यस्मात् शप्रत्ययः पुनः धात्वादेशः इत्यनेन सकारः पुनः पररूपं सर्वं भूत्वा साहयः इति साहयः अनुपसर्गात् प्रलिपः अनुपसर्गालिपः इत्युक्तं यत्र उपसर्गः नास्ति तदा एव अयं शप्रत्ययः यत्र उपसर्गः भवति तदा शप्रत्ययो नास्ति अतः तत्र प्रलिपः इत्येव भवति तत्र नुमागमः अपि नास्ति एवं नौ लिङ्गैर्वाच्यः विलिम्पाः देवाः नीच् उपसर्गः भवति तर्हि तदनन्तरं लिपुधातुः अस्ति तर्हि तदा उपसर्गत्वेपि शप्रत्ययः भवत्येव नौ लिङ्गैः वाच्यः शप्रत्ययः भवति
वक्तव्यः इत्यर्थः। तेन नी पूर्वोक्तप्रत्ययः गुणागुणः पूर्वोक्तसर्वाः प्रत्ययाः भवति। तेन निलिम्पाः इति सम्बन्धः। अनन्तरं दवादिषु विद्ये सौम्यायां दवादिषु उपपदेषु विन्दधातोः सौम्यायां मध्ये शप्रत्ययो भवति। गो इति उपपदपूर्वक विन्दधातोः शप्रत्ययः गो नाम विद् शप्पु नुमागमः गो बिन्दु पुनः शप्रत्ययः गो बिन्दु अधोगुणपादकं गोविन्दः इति। अस्मिन् व्युत्पत्तिः का इत्युक्ते गाः उपनिषद्वाचः विन्दति इति गोविन्दः उपनिषद्वाचः विन्दति नाम उपनिषद्भिः यः परमात्मा बोध्यते तादृश अर्थान् सर्वान् विन्दति नाम लभते सः गोविन्दः उपनिषद्वाचः इत्यर्थः। गो उत्पन्न లేదా గోకి గోపదస్య బహవః అర్థాः గోపదస్య వాక్య నూట అర్థాలు ఉన్నాయి కిరణాలు ఇక్కడ అలా అన్వయిస్తా గోప విందహాన్ని గాహ గాహ విందతి అదే అడుగుతున్నా గాహ విందతి అదే గోభిः విద్యతే इति वयं कर्मणि वयं वक्तुं शक्नुमः। अत्र कर्तरि तथा उक्तं गाः विन्दति कर्मणि वदामः तर्हि गावः विद्यन्ते गावः विद्यन्ते इति वदेम। అవును అక్కడ కారణం गावः विद्यन्ते गोभिः विद्यते इति अत्र नास्ति। वयम् अन्यया रीत्या वयं तथा वक्तुं शक्नुमः। तदेव गावः विद्यन्ते गावः विद्यन्ते प्रथमान्ते गाः विन्दति क्षम्यतां गाः विन्दति कः विन्दति गो परमात्मा वेङ्कटेशः गाः विन्दति एवं वदामः वेङ्कटेशः गाः विन्दति एकवचनान्तम्। इदानीं प्राप्नोति वेङ्कटेशः गाः प्राप्नोति गावः वेङ्कटेशम् उपगच्छन्ति इति वदेम। గాహ అంటే ఏంటి గాహ అంటే गावः అదే గౌ గావः అదే మరి గాహ वेङ्कटेशं నాకు గాహ నాకు బాగా వినపడలేదు ఏంది గాహ एवं गावः वेङ्कटेशम् उपगच्छन्ति। तदेव अत्र गोपदस्य बहवः अर्थः तत्र वागर्थः वाङ् नाम मन्त्रः वेदमन्त्रः एवं వహ వేదమంత్రమా గోపదానికి చాలా అర్థాలు కాదు గా అంటే వినాయకుడు కూడా మళ్ళీ గక అధిపతి వినాయకుడు గకారానికి వినాయకుడు అనే కాదు గకారానికి అజ్ఞానం అని అర్థం తెలియదు ఎప్పుడు గకారం గురుపదంలో గకారం అజ్ఞానం అని చెప్తారు కదా గురుపదం వ్యుత్పత్తి చెప్తున్నప్పుడు గకారం అజ్ఞానము రేప దేని తత్వ ప్రకాశము गन्धातोः दोषप्रत्ययसति गो इति सिद्ध्यति इति एका व्युत्पत्तिः परन्तु बहवः तत्र दोष गमे दो प्रत्यय अत्र भवन्तः वेदभाष्यं पश्यन्ति तर्हि एकया रीत्या न उच्यते। तत्रापि वयं शाकटायनमुदानि सूत्राणि दृष्टवन्तः अन्य व्याकरणकर्ता अन्यानि पुनः सूत्राणि नाम रचयामः अन्यरीत्या एवं रचयामः रचयामः अत्र अन्यत् वाक्यमस्ति अन्यत् वाक्यमस्ति तत्र गवादौ अन्यत् पदमस्ति आरण्यकं नाम
अरविन्दः अराणि विन्दति अराणि कानि इत्युक्ते चक्रस्य मध्यभागतः चक्र अग्रभागपर्यन्तं मध्ये विद्यमानकाष्ठविशेषः अरपदेन उच्यते చక్రారందే దక్షిణ భాగ్యం అంది ఆ? చక్రారందే ఏం లేదు ఓస అదే ఓస అదే కాళిదాస్ బోర్డు కాదు చెప్పాడు దాంట్లో చక్ర అరవిందేనా చక్ర అరవిందేనా కాదు రిమ్ముకి దాన్ని ఏమంటారు ఆ రిమ్ముకి మధ్యలో ఉండే బోల్ట్కి ఆ రెండింటిని కనెక్ట్ చేసే ఓసలు అరాలు అదే एतत् सर्वैरपि ज्ञातमिति मया अनुवादेन कृतं मार्गमुद्दिश्य శ్రాక్ అక్కడ కాళిదాస్ नेमि इत्युक्ते నేమి नेमिवृत्तयः इत्यस्ति నేమి వృత్తయः కాళిదాస్ ప్రయోగం అంటున్నారు కదా అందుకని నేమి వృత్తయः नियन्तु नेमिवृत्तयः इति कालिदासेन प्रयुक्तं माता अत्र स्मारयति तत्र नाम नेमेः चक्राग्रस्य मध्यभागः अरपदेन उच्यते तादृश दलानि विन्दति यः सः अरविन्दः इत्यर्थः तदापि आदित्यपूर्वक विदधातोः संज्ञायामध्ये शप्रत्ययो भवति तेन अरविन्दम् इति सिद्ध्यति अरविन्दम् अशोकञ्च नाम అమరం अमृतोषे अनन्तरं ददा మన్మథ బాణాలు చిన్నవి మన్మథ బాణాలు ददाति दधाति नाम दाधातुः धाधातुः एकाभ्यां धातुभ्यामपि शप् प्रत्ययो भवति विकल्पेन शः स्यात् दाधातोः शप् प्रत्ययः दा शप् दा आ इदानीं शप् प्रत्ययः शीतस्ति कृत्वा पुनः कर्तरिशप् इत्यनेन शप् प्रत्ययः तस्य दाधातोः नाम जुहोत्यादित्वात् जुहोत्यादित्य श्लुः इत्यनेन श्लुना तस्य शप् प्रत्ययस्य अपहारः तेन शा आ दददा आ इत्यादि इदानीं श्लोक इति सूत्रेण धातोः द्वित्वम् अभ्यासकार्याणि दा दा आ इत्यस्ति इदानीम् आकारस्य आतोलोपयुज्ये इत्यनेन लोपः दद् आ दद सुभाषितकार्यसूत्रेषु ददः इति सिद्ध्यति एवं दधः धा धातोः शप्पु धा आ पुनः शप्पु श्लु द्वित्वम् अभ्यासकार्याणि द धा आ पुनः आतोलोपयुज्यतेन आकारलोपः दधः इति सिद्ध्यति अत्र शप् प्रत्ययः विकल्पेन भवति इति उक्तमिति कृत्वा तदभावे कः प्रत्ययः भवति इत्युक्ते अग्रे वक्ष्यते स्यात् इति व्यधासु इति सूत्रेण अग्रे वक्ष्यते आदन्तदातुभ्यः न प्रत्ययः भवति सः न प्रत्ययः पक्षान्ते भवति शप् प्रत्यये ददः दधः इति रूपाणि न प्रत्यये दायः धायः इति भवति तदग्रे वक्ष्यते अत्र प्रसङ्गतः पुनः अन्यः कश्चन विचारः उच्यते अनुपसर्गात् इत्येव पूर्वसूत्रात् अनुपसर्गः इत्येव वर्तते अतः उपसर्गः यदा उपपदत्वेन नास्ति तदा एव अयं शप् प्रत्यये विकल्पः इति कृत्वा अत्रापि यत्र उपसर्गः न भवति तदा एव दाधातोः धाधातुः शप् प्रत्ययो भवति यदा उपसर्गः भवति तदा शप् प्रत्ययः नास्ति तदा आतुश्चोपसर्गे इति सूत्रेण कप् प्रत्ययः भवति तेन प्रथः प्रथः इति भवति उपसर्गे सति एवम् अनन्तरं ज्वलिति कसन्तेभ्यो नः ज्वलिति कसन्तेभ्यः इति शब्दस्य आदिः इत्यर्थः ज्वल् इति येषान्ते ज्वलितयः कस् अन्तः येषान्ते कसन्ताः जलितयश्च कसन्ताश्च जलिति कसन्ताः तेभ्यः जलिति कसन्तेभ्यः इति विग्रहः
नाम जल् इत्यारभ्य कस्यचित् धातु पर्यन्तं धातुपाठे ये पठिताः धातवः तेभ्यः धातुभ्यः न प्रत्ययः भवति इत्यर्थः। धातुपाठः प्रमाणं जल् धातुमारभ्य कस् धातुपर्यन्तं ये मध्ये धातवः तेभ्यः न प्रत्ययो भवति। एवम् अल्पसङ्ख्यादित्यं वर्तते एवमेव विभाषा इत्यपि वर्तते। तदेव अत्र उच्यते इति शब्दः आद्यर्थः जलादिभ्यः कसन्देभ्यः वा नः स्यात् विकल्पेन न प्रत्ययो भवति। ज्वलधातुः न प्रत्ययः ज्वल्लु न अनुबन्धः ज्वल्लु आ उपधातुभिः ज्वालु आ ज्वालः इति सिद्ध्यति। एवं जलुपादेव अनुबन्धलोपानन्तरमेव खलु असाधुत्वं द्रष्टव्यम्। अतः अत्र इदं किञ्चित् वक्तव्यम्। न प्रत्यये ज्वालः इति अच् प्रत्यये ज्वालः इति न तेषां प्रश्नः अच् ज्वल्लु इत्यनयोः सारूप्यात् अपवादप्रत्ययः उत्सर्गं नित्यं प्रवाच्य एकमेव रूपं भवेत् इति। पूर्वसूत्रे दधाति दधात्यो विभाषा इति सूत्रे किञ्चित् वक्तव्यमस्ति। किञ्चित् इत्युक्ते नाम वासरूपन्यायस्य तत्र सम्बन्धः अस्ति। अतः अत्र विभाषापदं महोदय अन्यथा अत्र विभाषापदं नापेक्षितम्। अत्र किमुच्यते यदि वासरूपन्यायः अस्ति तर्हि विभाषापदं किमर्थम्? अत्र विभाषापदं पुनः अधिकतया अस्ति इति कृत्वा अत्र वासरूपन्यायेन विभाषा एवं तदेव पूर्वसूत्रे ददाति ददात्यो विभाषा इत्यत्र विभाषाग्रहणम् असाधुत्वं नाम अनुबन्धलोप अनन्तरमेव द्रष्टव्यम् इत्यत्र ज्ञापकम् उच्यते। अन्यथा तत्र विभाषापदं व्यर्थम्। यतः शप्रत्ययः न प्रत्ययः उभावपि असरूपादिति कृत्वा असरूपयोः वासरूपन्यायेनैव विकल्पः सिद्धः इति कृत्वा पुनः अस्मिन् सूत्रे विभाषापदं व्यर्थम्। एवं च तत्रत्यं विभाषापदं नाम पूर्वम् एका परिभाषा उक्ता नानुबन्धकृतम् असाधुत्वम् इति परिभाषां ज्ञापयति। तथा सति इदानीं वासरूपन्यायेन अत्र नित्यं बाधः। तथा सति पूर्वसूत्रे न प्रत्ययः शप्रत्ययं नित्यं बाधेत इत्यस्ति। अतः तद्बाधनाय विभाषापदं चेतार्थं भवति इत्युक्ते वासरूपन्यायस्यापि बाधनार्थम् अत्र विभाषापदम्। उत्तरसूत्रे प्रयुक्ते दर्ति कसन्तेभ्यो नमः इत्यत्रापि विभाषापदं न वर्तते इत्युक्त्वा वासरूपन्यायस्य नाम बाधः अनिर्णीयते। तदेव पूर्वसूत्रे वक्तव्यमासीत् नाम ज्ञापकचतुष्टये पुरतः वैयक्ष्यं पश्चात् किञ्चित् अर्थकल्पनं स्वान्ते चार्थार्थम् अन्यत्र फलम्।
एतत् सर्वं प्राप्यते दासरूपं शनप्रत्ययोः असरूपयोः सत्त्वात् विकल्पः वास्तुत्वस्यामित्यनेन सिद्ध्यति एवमेव सिद्धे अत्र विभाषापदं व्याख्यं पूर्वः वैयर्थ्यं पश्चात् किञ्चित् अर्थकल्पनं कः अर्थः तत्र कल्प्यते इत्युक्ते नानुबन्धकृतम् असारूप्यम् इति रूपः अर्थः कल्प्यते अनुबन्धकृतं सारूप्यं विकल्पेन बाधकप्रयोजकं न भवति इत्यर्थः कल्प्यते एवं कल्पनानन्तरम् अत्र ददाति ददाति विभाषा इत्यत्र स्वांशे चारितार्थ्यम् अत्र शरणप्रत्ययोः अनुबन्धकृतमेव सारूप्यमस्ति इति कृत्वा एवंविधं सारूप्यं विकल्पेन बाधकप्रयोजकं न भवति इति कृत्वा न प्रत्ययः शप्रत्ययं नित्यं बाधेत यदि नित्यं बाधेत तदा अत्र विकल्पार्थः न सिद्ध्यति अतः स्वांशे चारितार्थ्यम् अस्ति तदेव अनुबन्धकृतमेव इदानीम् अनुबन्धकृतमेव सारूप्यम् असारूप्यं नास्ति न शौ इमौ असरूपौ असरूपौ इति कथं लभ्यते अनुबन्धेन लभ्यते यदि अनुबन्धः नास्ति उभावपि स्वरूपादेव न प्रत्यये नकारः शप्रत्यये षकारः इमा उभौ अनयोः प्रत्यययोः असारूप्यं नाम जनयन्ति अतः अत्र असारूप्यं किं कृतम् इत्युक्ते अनुबन्धकृतम् एवंविधम् अनुबन्धकृतम् असारूप्यं विकल्पेन बाधकप्रयोजकं न भवति नाम नित्यं न प्रत्ययः स्यात् विकल्पेन शप्रत्ययः न स्यात् अतः अत्र पुनः विभाषाग्रहणम् अपेक्षितं स्वांशे चारितार्थ्यम् एवं कथनेन पुनः वासुपन्यायस्य बाधः पृष्टः एवञ्च सः सर्वोऽपि विषयः अत्राप्यस्ति पूर्वसूत्रे मया वक्तव्यमासीत् परन्तु अत्र मूले नास्ति समयः गच्छति इति कृत्वा मया नोक्तम् अयं विषयः भवतां నెమ్మదిగా చెప్పి కంగారు నెమ్మదిగా దేవుడు చెప్తా ఇంకోసారి అది అయిపోయింది కంగారు ఎందుకు అవుతుంది నెమ్మదిగా చెప్పు పరిగెత్తలేదు अत्र पक्षे अक्स्प्रत्ययः नन्दिकरे पचाभ्योल्मिनिचः इत्यनेन अक्स्प्रत्ययः तेन नप्रत्यये ज्वालः अक्स्प्रत्यये ज्वलः एवं चालः चलः इत्यादि रूपाणि सिद्ध्यन्ति आन्तसर्गात् इत्येव वृत्ति उपसर्गपूर्वकजलधातोः अयं नप्रत्ययो न भवति एवं तदा तदा विभाषा अत्र उज्ज्वलः इत्येव भवति ज्वालः इति न भवति अत्र इदम् एवम् अनन्तरं तनोते उपसर्गः यः अनुसर्गार्थी विभागः इति न सम्पद्यते अवतनोति इति अवतानः अवैत् उपसर्गपूर्वक तनुधातोः न प्रत्ययः भवति इति वक्तव्यं तनोतेः उपसञ्चारणम् अत्र वार्तिके उपसर्गः उपपदत्वेन अस्ति चेदपि नाम न प्रत्ययः भवति एवम् अवतनोति इति अवतानः अवतनोति इत्यत्र अवैत् उपसर्गपूर्वक तनुविस्तारे धातोः न प्रत्ययः अनेन वार्तिकेन अवतनु न अवतनु आ इदानीं अवतनु आ इत्यावस्थायाम् अनेन आतोद्गायः इत्यनेन बहुधा उक्तो अवतान सुवर्णकारेषु अवतानः इति सिद्ध्यति అర్థం ఏమిట్రా एवम् అర్థం ఏమిటి अवतनोति అంటే అర్థం తనోది అదే అవతనోతి అంటే దాన్ని అనుసరించి విస్తరిస్తుంది అనుసరించి తను శరీరం అనుకుంటున్నా తను విస్తారే శరీరం తను విస్తారే ధాతు తనోతి తుందా తున్వంతేనా అదేనా సార్ ధాతుగా
एवम् अत्र ददाति दधात्मविभाषा इत्यत्र नाम दाधातोः शप्रत्ययः उच्यते शप्रत्ययः कं बाधते इति एकवारं द्रष्टव्यम् एकं क्षणम् भवतु वयम् अग्रिमसूत्रम् अनन्तरकक्षायां गच्छामः अत्र ददातदस्य विभाषा इत्यत्र किञ्चित् इतोपि द्रष्टव्यमस्ति यदि शक्यते अनन्तरकक्षायां पुनः पश्यामः एवम्